निवेशयन्नमृतं मृदञ्च हिरण्येन सवितारतेना देवो जातिवो नानिपतिन्न ब्रह्मकञ्जयामहे सुगन्धिं पुष्टिवर्धनं वा उर्वारुकमिव वन्दनान् मृत्योर्मुक्तीयमामृतात् पुरोदनीयव्यवाहमुकुर्वे देवां आसादयादिह इमं देवासवदनगो सुतवं महते चतुराय महते ज्येष्ठाय महते ज्ञानराज्याय इन्द्रसेन्द्रियाय मुख्यपुत्रममुखे पुत्रमचैविक एकभूमि राजा सोमोऽस्माकं ब्राह्मणानाग्नुराजा तिष्ठते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वेण चत्राणि रूपमस्मिन् व्याप्तं वैघाणं सर्वलोकं वैघाणः मयो भूस्थान ऊर्जे दधातनः महेरणाय चक्षसे ओम अग्निर्मूर्धादिवागुत्पतिः पृथिव्यायम्मा अपाग्नुरेताग्नुजिन्वधि जलक्रन्दः प्रथमञ्जायमान उदन्तसमुद्रादुतवा पुरीघात चारिणसबाहो सुतं महि जातं ते अर्वन्ना पृथिवीनो भवानक्षरा निवेशने दक्षानः शर्मसवृताः ओमुद्बुद्धस्वाग्ने गृहीत्वमेषा पूरते सत्त्वमयञ्च अस्मिन् तदते द्वित्वरस्मिन् विश्वे देवा यजमानश्चेत् विष्णोरराटमसु विष्णोः सत्रेतो विष्णोः सूरस्य विष्णो ध्रुवो श्री वैष्णवमसि विष्णवे त्वात् इदं विष्णुर्विचक्रमेत्रे दानि ददे पदं मासमूढमस्य पाग्नुसुरे स्वाहा ॐ बृहस्पति अद्यत्रयो अरहाधिमति वातु कृतमज्जने गोजदीदयक्षवसरित तस्मात् सुद्रविणं देहि चिदं ब्रह्मन् ब्राह्मणो ब्रह्मवचसि जायतां महाराशे राजन्यः सूरैकभ्यो दिव्याधि महारथो जायतां द्रौग्धी धेनुरोडानडवानासुः सप्तिः पुरन्दिन्योर्गाजिनोरधेष्टाः युवास्य वीरो जायतां निगामे निगामेनः प्रजन्यो वरगतु बलवत्यो नवो गदयः तां योगक्षेमो नः कल्पतां द्रविदारमिन्द्रकुम्भवे हवे सुवकुंसूरमिन्द्रं शुक्रं पुरहूतमिन्द्रकुंसदिनो मघवाधातीन्द्रः ओमन्नात्परिसृतोरसं ब्रह्मणा व्यभिवचरम्भयः सोमं प्रजापतिः कृतेन सत्यमिन्द्रियं विपानकुलुक्रमन्दस इन्द्रसेन्द्रियमिदं वयोमृतं मधु सजोगा इन्द्रदगणो मर्दभिः सोमं विवोद्रः सूरविद्वान्न जहि शत्रुरपमृतो नुदस्वाता भयं कृणो विश्वतो नः हरित्यैरासनासीन्द्राण्यः पुनीकाः भूकादिकर्माय दिक्व शन्नो देवी रविषया भो भवन्तु पीतये संयो जमाय त्वाङ्गिरस्वती पितृमते स्वाहा स्वाहा घर्माय स्वाहा घर्मः प्रजापतेन त्वदे धान्यन्यो पुष्पारूपाणि वरिता बभूव यत्कामास्ते जुह्वस्तन्नो कयानशित्रा भुवधूतिसरावृतः सखा कयाशजितया घृता कार्किरसि समुद्रसर्वाक्षत्यान्नयामि समाभिरग्मतसमोखरीभिरोखरीः नमोऽस्तु सर्वेभ्यो जे के च पृथिवी मनोजे अन्तरिक्षे जे जीवितेभ्यः सर्वेभ्यो नमः केटुं गृह्णवन्न केटरेपेशो मृजा अपेक्षसे समुखर्धिगजायताः चित्रावसो स्वस्तिते पारमसीय ब्रह्मजज्ञानं प्रथमं पुरसा द्विधीवरः सुरुजोभेन आवः सर्वज्ञा उपमा सविषाः सतश्च विवाह ॐ आकृष्णेन रजसा वर्धमानो निवेशयन्नमृतं मृदञ्च हिरण्येन सवितारथेन देवो जातिभुवनानि पश्यन् ॐ जपाकुसुमसङ्काशं काशपेयं महदुदिन्दमोरिं सर्वपापघ्नं प्रणतोऽस्मीवागरम् ॐ रां ह्रीं रवसा सूर्याय नमः ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अग्निन्दूतं पुरोदरे अव्यवाहमुपब्रुवे देवाम् आसादयादिह शन्नो देवी रविषया भो भवन्तु पीतये संयोरविस्रवन्धुनः नीलाञ्जनसमाभासं वैपुत्रं युवाग्रजं छायामार्दण्डसम्भूतं तन्नमामि शनैश्चरम् ॐ प्रां ह्रीं रवसा शनैश्चराय नमः ॐ शन्नो देवी रविषया भो भवन्तु पीतये संयोरविस्रवन्धुनः जमाजित्वाङ्गिरस
स्वाहा स्वाहा कर्माय स्वाहा कर्मः पित्रे प्रजापतेन त्वरितन्यन्योऽप्युपा रूपाणि परिदा बहुवा जित्कामास्ते व्योमस्तन्नस्तेपदयोरणीनाम् सर्वेगां वा वेदानाग्रसुतां सर्वे गामे तद्वेदानाग्रसेना विगिञ्जति शान्ति शान्ति शान्तिः अभिषेकस्नानं समर्पयामि नवग्रहदेवताभ्यो नमः अभिषेकस्नानं समर्पयामि अभिषेकस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धजलाचमनीयं समर्पयामि सबिन्दुसिन्धुशुस्कलत्तरङ्गभृङ्गरञ्जितं द्विषत्सु पापजातजातकारिवारिसंयुतं कृतान्तदूतकालभूतभीतिहारिवरमरे त्वदीय